ॐ ह्रीं अर्हं अस्या उषा नमः ॐ ह्रीं अर्हं अस्या उषा नमः ॐ ह्रीं अर्हं अर्हं वं वं मं मं हं हं सं सं तं तं पं पं झं झं व्यं वं वि झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्राविदवै नमोऽर्थे भगवते श्रीमते वैष्णवीचामि नमः स्वाहा ॐ ह्रीं श्रीं क्लीं ऐं नमस्याहुषा नमः सर्वविघ्नविनाशं शान्तिं तुष्टिं ॐ ह्रीं श्रीं क्लीं ऐं नमस्याहुषा नमः सर्वविघ्नविनाशं शान्तिं तुष्टिं पुष्टिं कुरु कुरु ॐ ह्रीं सर्वविघ्नविनाशं शान्तिं तुष्टिं पुष्टिं पूजिकानां प्रतिपालकानां यतीरसामान्य तपोधनानां